नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। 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 नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं। तं नमामि शनैश्चरं। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरं। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं। तं नमामि शनैश्चरं। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरं। नीलाञ्जन समाभासं। रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जन समाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। आप सभी पर शनिदेव की कृपा बनी रहे। ऐसा ही भक्तिपूर्ण कंटेंट देखने के लिए हमारे भक्ति कोश चैनल को अवश्य सब्सक्राइब करें। कमेंट में जय शनिदेव अवश्य लिखें। वीडियो को लाइक करें और अपनों के साथ शेयर करें। धन्यवाद। आपका दिन शुभ रहे।